अक्षरे नारायणाय पञ्चाक्षराणि
एतद्वैनारायणस्याष्टाक्षरं पदं योह वैनारायणस्याष्टाक्षरं पदमध्येति अनपब्रवत् सर्वमायुधेति विन्दते प्राजापत्यकुमरायस्पोषं गोपत्यं ततो मृतत्वमश्नुतेतोमृतत्वमश्नुत इति य एवं वेद प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकारमकारमकार इति तानेकधातो भरत्तदेवतोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ओम नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदम्बरं पुण्डरीकं विज्ञानघनम् तस्मात्तदिदावन्मात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मभूतस्थमेकं नारायणं कारणरूपमकारपरं ब्रह्म ఒక జయకుడు ఉంటే ఒక జయకుడు ఉండాలి. ఓం తధేక్రావన్నాగార్గనిష్ణాసుకవాజనాదనబలంగాజ్ఞాయకం శ్రీదారిదోదకరమధ్యోదరగదేనోహరేవోవతవనోపనాదచంద్రేనవతనదోసోయస్యరస్కవేహే నమస్కారాయ నమస్యం భవేద ఓకే